नमस्काराः बन्धवः। अद्य वयम् एतद्धातोः लिटि लकारे प्रारब्धां प्रक्रियाम् अग्रे कथयामः। ह्यस्तने पाठे एतद्धातोर् लिटि लकारे इजादेश्च गुरुभूतो नृच्छः इति सूत्रेण धातोः परः आम् प्रत्ययो विहितः। आमन्तात् परस्य लिटः आमः इति सूत्रेण लुक् कृतः। लुकि कृते एधाम् इति रूपं जातम्। तस्य प्रत्ययलक्षणेन कृदन्तत्वात् प्रातिपदिकसंज्ञायां स्वाद्युत्पत्तौ कृण्वेजन्तः इति सूत्रस्य व्याख्याभेदेन यस्मिन् पक्षे अव्ययसंज्ञा जायते तस्मिन् पक्षे अव्ययात् अप्सुपः इति सूत्रेण सुपो लुकि, यस्मिन् पक्षे अव्ययसंज्ञा न भवति तस्मिन् पक्षे आमः इति सूत्रेणैव सुपः अपि लुकि कृते सुबन्तम् एधाम् इति रूपम् अस्माकं समक्षम् अस्ति। अग्रे प्रक्रिया वक्तव्या। अग्रे किं भवति? एधाम् इत्यस्मात् परः क्री लिट् भू लिट् अस् लिट् इत्येतेषां त्रयाणां लिडन्तानां धातूनाम् अनुप्रयोगो भवति। तम् अनुप्रयोगं वक्ति सूत्रेण। सूत्रमस्ति क्रियचानुप्रयुज्यते इति। अनेन सूत्रेण त्रयाणाम् अपि धातूनां लिट्पराणाम् अनुप्रयोगो भवति। कथं? प्रथमं सूत्रस्य अर्थो वक्तव्यः। वृत्तौ लिखितम् आमन्तात् लिट्पराः कृभ्वस्तयः अनुप्रयुज्यन्ते। कथम् अयम् अर्थः सञ्जातः? प्रथमम् आमन्तात् इति विचारणीयम्। आम् वर्तते कास् प्रत्ययाद् आम मन्त्रे लिटि इति सूत्रे। तस्मात् आम् इत्यस्य अनुवृत्तिरस्ति। तत्र यद्यपि प्रथमा वर्तते किन्तु अत्र विभक्ति विपरिणामेन पंचमी ज्ञेया आमः। आम् इति च प्रत्ययः अस्ति। प्रत्ययग्रहणे तदन्तग्रहणं भवति। अतः आमः इत्यस्य अर्थो भवति आमन्तात्। आमन्तात् इति अर्थस्तु जातः। अग्रे लिटि लिटि लकारे परे सति क्रिय अनुप्रयुज्यते। सूत्रे तु क्रिय इति एकस्यैव धातोः अनुप्रयोगः उक्तः, किन्तु वृत्तौ लिखितं कृभ्वस्तयः अनुप्रयुज्यन्ते। सोऽयम् अर्थलाभः कथं सञ्जातः इति जिज्ञासा विधातव्या अस्माभिः। सूत्रे अस्ति क्रिय क्रिय धातुः एकः अस्ति। तर्हि लिट् परकः क्रिय अनुप्रयुज्यते इत्यर्थः स्यात्। परन्तु अर्थः कः कृतः अस्ति? लिट् पराः कृभ्वस्तयः अनुप्रयुज्यन्ते। वृत्तौ भूधातोः अशधातोश्च यः अनुप्रयोगः उक्तः स अर्थः कुतो लभ्यते इति
अस्माभिः जिज्ञास्यते। ताम जिज्ञासां स्वयं ग्रंथकारः समाधत्ते लिखति आम प्रत्ययवत् क्रियोनुप्रयोगस्य इति सूत्रे क्रियग्रहण सामर्थ्यात् अनुप्रयोगः अन्यस्यापि इति ज्ञायते। अनुप्रयोगः आमन्तात् परः एकस्य क्रियः एव धातोः न भवति, अपितु अन्येषाम् अपि धातूनां भवति अनुप्रयोगः। कथं ज्ञायते? अग्रे सूत्रम् आयाति आम प्रत्ययवत् क्रियोनुप्रयोगस्य। तत्र क्रियः अनुप्रयोगस्य इति उक्तम्। अर्थो वक्ष्यते अनुप्रयुज्यमानात् क्रियः आम प्रकृत्या तुल्यम् आत्मनेपदं भवति। अत्र अनुप्रयुज्यमानात् इत्यस्य विशेषणम् अस्ति क्रियः। तेन किं क्रियते? अन्येषां धातूनां व्यावर्तनं क्रियते। यतोहि विशेषणं व्यावर्तकं भवति। स्वेतरेषां व्यावर्तनाय विशेषणपदं दीयते। यथा शुक्लः पटः इत्युक्ते शुक्ल इति विशेषणेन किं क्रियते? शुक्लेतर रंगाणां वर्णानां व्यावृत्तिः क्रियते। शुक्लः पटः इत्युक्ते शुक्लः पटः आनीयताम् इत्युक्ते शुक्लः एव वस्त्रः आनेतव्यो भवति, न तु रक्तः पीतो वा। यथा शुक्लपदेन शुक्लेतरेषां रक्तपीतादीनां व्यावृत्तिः कृता, तथा अत्रापि सूत्रे क्रियः इति विशेषणेन कस्यचित् व्यावृत्तिः कर्तव्या। अन्यथा यदि एकस्यैव क्रिय धातोः अनुप्रयोगः स्यात् तदा तु क्रियः इति वचनस्य आवश्यकता नास्ति। तदा किं सूत्रयितव्यम्? आम प्रत्यय पदानुप्रयोगस्य। अनुप्रयुज्यमान यह धातुः कः धातुः? क्रिय धातुः। तस्मात् धातोः आम प्रत्ययवत् आम प्रत्यय प्रकृतिवत् आत्मनेपदं भवति। इस सूत्र से अर्थः जातः। तत्र क्रियः इति विशेषणं किमर्थं दत्तम्? नूनम् अनेन विशेषणेन कस्यचित् अन्यस्यापि अनुप्रयोगः प्राप्तः अस्ति इति ज्ञायते। ज्ञायते न वा? यदि एकस्य क्रिय धातोः एव अनुप्रयोगः स्यात् तदा क्रियः इति विशेषणम् अनावश्यकं स्यात्। किन्तु सूत्रे क्रियः इति अनावश्यकं विशेषणम् इति स्वीकर्तुं शक्यते? नहीं, अत्र किमपि अनावश्यकं नास्ति। अतः क्रियः इति विशेषणेन किं बोध्यते? यत् अनुप्रयोगः केवलं क्रियः एव न भवति, अपितु अन्यस्यापि धातोः भवति इति तु विज्ञापितम्। परन्तु अन्यस्यापि धातोः भवति अनुप्रयोगः, तर्हि कस्य धातोः भवति इति जिज्ञासा भवति। क्रियं भिन्नस्य कस्य अन्यस्य धातोः अनुप्रयोगो भवति इति जिज्ञासायां तत्समाधानार्थं ग्रंथकृता उच्यते। तेन कृभ्वस्ति योगे इत्यतः क्रियो द्वितीयेति ञकारेण प्रत्याहाराश्रयणात् कृभ्वस्ति लाभः। क्रिय भिन्नस्य अन्यस्य धातोः भूधातोः किंच असधातोः अनुप्रयोगो भवति। कथम अयम अर्थः लभ्यते?
तत्र उच्यते सूत्रे क्रिय च अनुप्रयुज्यते लिटि इत्यत्र क्रिय इति धातुग्रहणं नास्ति। तर्हि किमस्ति? प्रत्याहाराश्रयणम् अस्ति। क्रिय इति प्रत्याहारः वर्तते अत्र। कुत्र दृष्टः क्रिय प्रत्याहारः? अजादयस्तु प्रत्याहाराः सन्ति इति अस्माभिः ज्ञायते। शुप् अस्ति, तिङ् अस्ति। किन्तु क्रिय प्रत्याहारः कुत्र निर्मितः? कथं निर्मितः? केन दृष्टः? दृष्टो भवद्भिः श्रुतम्? अत्र श्रोतव्यम्। क्रिय प्रत्याहारः अस्ति। कथं जातः प्रत्याहारः? जनन्ति आदिरन्त्येन सहिता इति सूत्रेण अन्त्येन इता सहितः आदिः प्रत्याहारो भवति। सः मध्यगानाम् आदेश्च संज्ञा भवति, बोधको भवति। तो अत्र क्रिय प्रत्याहारः अस्ति। कथं? इत संज्ञकः यङ्कारः वर्तते। कुत्र वर्तते? क्रियो द्वितीयेति सूत्रे। सूत्रमस्ति क्रियो द्वितीय तृतीय शंब बीजात् कृषौ। पंचमाध्याये चतुर्थ पादे सूत्रं वर्तते। तत्र क्रिय इत्यत्र इत संज्ञकः यकारः। अन्त्येन इता यकारेण क्रियो यकारेण सहितः आदिः। आदिः कः? आदिः क्रि इति शब्दः। कुत्र वर्तते? कृभ्वस्ति योगे संपद्य कर्तरि च्विः। अत्र आदिभूतः शब्दः अस्ति क्रि शब्दः। क्रि ञ उभयोर्योगे क्रिय इति प्रत्याहारः निर्मितः। क्रिय इति संज्ञा निर्मिता। यथा अच् अन्तेन इता चकारेण सहितः आदिः अच्, तथैव अत्र अन्तेन यकारेण सहितः आदिः क्रिः। क्रि इति सः भवति क्रिय। क्रिय इति संज्ञा प्रत्याहारः। केषां बोधकः? तो प्रत्याहारो भवति मध्यगानाम् स्वस्य च बोधकः। स्वपदेन आदिः गृह्यते न अन्त्य। मध्यगाः के सन्ति? मध्यगौ स्तः भूः अश्च कृभ्वस्ति योगे। क्रि इत्यनन्तरं भू अस्ति, तदनन्तरम् अस् अस्ति। तो भू अस् एतौ मध्यगौ स्तः आदिः क्रि इति अस्ति। अतः क्रिय इत्यनेन प्रत्याहारेण क्रि भू अस् इत्येतेषां त्रयाणां धातूनां ग्रहणं भवति। प्रत्याहाराश्रयणेन क्रिय इति प्रत्याहारेण क्रि भू अस् इत्येतेषां त्रयाणां ग्रहणं भवति। ज्ञातम्? कृभ्वस्ति योगे संपद्य कर्तरि च्विः इति सूत्रम्। अन्ते प्रत्याहारार्थं क्रियो द्वितीय तृतीय संभात् कृषौ इति सूत्रम्। अनयोः सूत्रयोः मध्ये अन्यानि अपि अनेकानि सूत्राणि सन्ति। मन्ये प्रायः मध्ये सप्त सूत्राणि सन्ति। कृभ्वस्ति योगे संपद्य कर्तरि च्विः पंचमाध्याये चतुर्थे पादे एतानि सूत्राणि सन्ति। तेषु सूत्रेषु एकं सूत्रं वर्तते अभिविधौ संपदा च। तत्र संपदा इत्यत्र संपूर्वकः पद धातुः अपि अस्ति। मध्यगतः क्रि इति आदिः
क्रियो द्वितीय इति सूत्रे यकारः संज्ञकः अन्त्यः तयोर्मध्ये यथा भूः अस्ति यथा अस् अस्ति तथैव संपूर्वकः पद धातुरपि वर्तते। अतः क्रिय प्रत्याहारेण तस्यापि ग्रहणं स्यात्। तर्हि तु क्रिय भू अस् संपद एतेषां चतुर्णां धातूनां अनुप्रयोगः स्यात्। अत्र तु त्रयाणाम् एव अनुप्रयोगः उक्तः। संपदः अनुप्रयोगः कुतो नोक्तः इति आशंका कर्तुं शक्यते। तस्याः आशंकायाः अपि समाधानं ग्रन्थकृता अग्रे वक्ष्यते। तत् पश्चात् व्याख्यास्यते। पूर्वम् अस्य सूत्रस्य अर्थः करणीयः। आमन्तात् इति अर्थः कथं जातः इति उक्तम्। क्रिय इति प्रत्याहारः अस्ति, तेन क्री भू अस् एते त्रयः धातवः ग्राह्याः इत्यपि उक्तम्। लिटि इति अस्ति, लिटि क्री लिटि भू लिटि अस् अर्थात लिट् परकाः एते त्रयः धातवः, अर्थात क्री लिट् भू लिट् अस् लिट् एते अनुप्रयोक्तव्याः। लिट् पराः कृभ्वस्तयः अनुप्रयुज्यन्ते। जातः सूत्रार्थः। लिटि परे सति क्री, लिटि परे सति भू, लिटि परे सति अस् अर्थात क्रीलिट् भूलिट् अश्लिट् एतेषाम् अनुप्रयोगो भवति। अनुः पश्चात् प्रयोगः, अप्रः अव्यवहितः प्रयोगः। एतेषाम् आमन्तात् परतया अव्यवहित परतया पश्चात् प्रयोगो भवति। अनुप्रयोग शब्देन अव्यवहितः पश्चात् प्रयोगो ज्ञातव्यः। न तु पूर्व प्रयोगः नापि व्यवहितः प्रयोगः। ज्ञातम्। अनुशब्देन पश्चात् प्रयोगो ज्ञातव्यः, अप्रशब्देन अव्यवहितः प्रयोगो ज्ञातव्यः। तथैव भाष्ये व्याख्यानात्, भाष्य व्याख्यानम् अत्र प्रमाणम्। एवं च सूत्रस्य अयम् अर्थः निर्गलितः यत् आमन्तात् लिट् पराः कृभ्वस्तयः अनुप्रयुज्यन्ते इति। कृभ्वस्तयः अयम् अर्थः कथं जातः इति व्याख्यातम्। आम् प्रत्ययवत् क्रियोनुप्रयोगस्य इति सूत्रे क्रियग्रहण सामर्थ्यात्। कथं क्रियग्रहण सामर्थ्यं तदुक्तं व्याख्यातम्। यदि एकस्य क्रियः एव अनुप्रयोगः स्यात्, अन्यस्य कस्यचित् अनुप्रयोगो यदि न भवेत्, तर्हि तत्र क्रियः इति विशेषण दानम् अनर्थकं स्यात्। अस्मिन् शास्त्रे अनर्थकं किमपि नास्ति। अतः क्रियः इति पदप्रयोगेण ज्ञाप्यते यत् अनुप्रयोगः अन्यस्यापि धातोर्भवति। अन्यस्य भवति चेत् कस्य अन्यस्य भवति? कथं ज्ञातव्यम् अस्माभिः अन्यस्य कस्य भवति? तदर्थम् उक्तं तेन तेन कृभ्वस्ति योगे इत्यतः क्रियो द्वितीयेति यकारेण। प्रथमं सूत्रम् अस्ति कृभ्वस्ति योगे सम्पद्य कर्तरि च्विः, तत्र क्रि शब्दः वर्तते। अन्ते सूत्रम् अस्ति क्रियो द्वितीय तृतीय संविजात् कृशौ, तत्र क्रिय इति शब्दे इत्संज्ञकः यकारः अस्ति। तेन अन्त्येन इता यकारेण सहितः आदिः क्रि इति शब्दः मिलित्वा क्रिय इति प्रत्याहारः संजातः। तेन मध्यगामिनोः भू अस् एतयोः स्वस्य अर्थात् आदेः क्रि इत्यस्य च ग्रहणं जातम्। एवं च प्रत्याहाराश्रयणेन क्रिय शब्देन सूत्रे क्रि भू अस् इत्येतेषां त्रयाणां बोधो भवति। क्रियो द्वितीयेति ञकारेण प्रत्याहाराश्रयणात् कृभ्वस्ति लाभः। क्रिञ्च अनुप्रयुज्यते इत्यत्र क्रिय शब्देन कथं त्रयाणां धातूनां बोधो जायते इति सम्यक्तया भवद्भिः अवगतम् न वा अवगतम्? अवगतम्।
तेषां क्रिया सामान्यवाचित्वात् आम प्रकृतीनां विशेषवाचित्वात् तदर्थयोः अभेदान्वयः। एधाम इत्यग्रे योजयन्तु। एधाम क्री लिट्, एधाम भू लिट्, एधाम अस् लिट्। अत्र एकस्मिन्नेव प्रयोगे एध इति धातुः वर्तते, क्री इति धातुश्च वर्तते, अथवा भू धातुः अथवा अस् धातुः वर्तते। तो एकत्रैव द्वौ धातुस्तः धातोः अर्थः भवति क्रिया, क्रियावाचकत्वं धातुत्वं, भ्वादिगण पठितत्वे सति क्रियावाचकत्वं धातुत्वं भूवादयो धातुवः इति सूत्रेण धातु संज्ञा विहिता। एध अपि क्रियावाचकः, क्री अपि अथवा भू अपि अथवा अस् अपि क्रियावाचकः। तत्र द्वे क्रिये जाते, तयोः क्रिययोः अन्वयः कथं भविष्यति इति प्रश्नः आयाति बुद्धौ। तं प्रश्नं समाधातुं ग्रन्थकृता उक्तं तेषां अनुप्रयुज्यमानानां क्रिभ्वस्तीनां क्रिया सामान्यवाचित्वात्। अनुप्रयुज्यमानाः एते धातवः क्रिया सामान्यवाचकाः सन्ति। यथा डुक्रिय करणे क्रियायां क्री धातुना क्रिया सामान्यं बोध्यते। तथैव यद्यपि भूसत्तायाम् इति उक्तम्, अस् भुवि इति उक्तम्, तथापि भू अस् एतौ अपि धातौ धातूनाम् अनेकार्थत्वात् क्री धातुवत् क्रिया सामान्यवाचकौ एव अत्र ग्राह्यौ, न तो क्रिया विशेष बोधकौ। यथा क्री धातुः क्रिया सामान्यवाची, तथैव अत्र भू धातुरपि अस् धातुरपि क्रिया सामान्यवाची एव अस्ति। तेन किं भवति? आम प्रत्ययः यस्मात् विहितः सः एध धातुः क्रिया विशेषवाची वर्तते। एध वृद्धौ वृद्ध्यर्थकः यद् धातुः अस्ति सः अस्ति क्रिया विशेषवाची। अयम् अनुप्रयुज्यमानः धातुः अस्ति क्रिया सामान्यवाची। तेन द्वयोः धात्वर्थयोः द्वयोः क्रिययोः परस्परम् अभेदान्वयो भविष्यति। यतो हि सामान्य विशेषयोः अभेदान्वयः व्युत्पत्ति सिद्धो वर्तते। अभेदान्वयो भवति कयोः? सामान्य विशेषयोः। क्रिधात्वर्थः सामान्य क्रिया, एधात्वर्थः विशेष क्रिया, अतः तयोः क्रिययोः अभेदेन संबंधेन परस्परम अन्वयो भविष्यति इति अनन्वयापत्तिर्न शंकनीया। वृद्ध्य भिन्ना क्रिया, क्रिधातोः अपि अर्थः क्रिया, भूधातोः अपि अर्थः क्रिया, अस् धातोः अपि अर्थः क्रिया, क्रिया सामान्य। एवं च एधां चक्रे एधां बभूव एधामाश एतेषु त्रिषु अपि प्रयोगेषु वृद्ध्य भिन्ना क्रिया इत्येवं रूपेण अर्थबोधो भविष्यति। तदेव उक्तं तेषां क्रिया सामान्यवाचित्वात्। तेषाम् अर्थात् अनुप्रयुज्यमानानां क्री भू अस् इत्येतेषां त्रयाणाम् अपि धातूनां क्रिया सामान्यवाचकत्वम् अस्ति। तस्मात् कारणात् आम प्रकृतीनाम्, आम प्रत्ययः यस्मात् धातोः विहितः सः आम प्रत्ययस्य प्रकृतिभूतो धातुः एधादि धातुः स च धातुः विशेष क्रियावाचकः वर्तते। अतः तदर्थयोः आम प्रत्यय प्रकृतिभूतस्य धातोः अनुप्रयुज्यमानस्य क्रि इत्यादेः धातोः परस्परम् अभेदान्वयः। कुतः? सामान्य विशेषयोः अभेदान्वयस्य व्युत्पत्ति लभ्यत्वात्।
कथम अन्वयः भवति इति व्याख्यातं, किन्तु पूर्वं यः प्रश्नः कृतः यद् क्री ञ अनयोः मध्ये यथा भूः अस् एतौ वर्तेते तथैव संपदिः अपि वर्तते अभिविधौ संपदा च इति सूत्रे प्रयोगात्। तर्हि मध्यगामिनः संपूर्वकस्य पदः अनुप्रयोगः कुतो न भवति? तस्य उत्तरम् अत्र दीयते। संपदिस्तु प्रत्याहारान्तर्भूतोऽपि प्रत्याहारे अंतर्भूतोऽपि अनन्वितार्थत्वात् न युज्य प्रयुज्यते। आम् अस्ति मध्यगामी संपदिः, परन्तु तस्य अनुप्रयोगो न भवति। कस्मात् कारणात्? यदि अनुप्रयोगः स्यात् तर्हि तस्य आम प्रत्यय प्रकृति भूतेन धातुना सह अन्वयः न संभवेत्। कुतः? आम प्रत्यय प्रकृतिरपि विशेष क्रिया वाचको धातुः। अयं यदि अनुप्रयुज्यमानः स्यात् तर्हि संपदिः अपि क्रिया विशेषवाचकः। अयं तु न क्रिया सामान्यवाचकः अस्ति। संपत्तिः क्रिया विशेषः। यथा वृद्धिः तथैव संपत्तिः। ततः विशेष क्रियावाचकयोः द्वयोः धात्वोः यौ अर्थौ तयोः परस्परम् अन्वयः कथं स्यात्? अन्वयो न भवेत्। अतः द्वयोः अर्थयोः अन्वयस्य असंभवात् कारणात् अत्र संपदेः अनुप्रयोगो न भवति। अपितु क्री भू अस् एतेषां त्रयाणाम् एव क्रिया सामान्यवाचिनाम् अनुप्रयोगो भवति। संपदिस्तु प्रत्याहारे अंतर्भूतः अपि। प्रत्याहारेण बोधयितुं शक्यः, तथापि अनन्वितार्थत्वात्। आम प्रत्यय प्रकृति भूतः अपि विशेष क्रियावाची, अयं संपदिः अपि विशेष क्रियावाची। अतः विशेषयोः क्रिययोः परस्परम् अन्वयो न संभवति। तस्मात् कारणात् न प्रयुज्यते, न अनुप्रयुज्यते। अस्य अनुप्रयोगो न भवति। इदानीं यावत् त्रयाणां धातूनाम् अनुप्रयोगे सति किं रूपं जातम्? एधाम क्रीलिट्, एधाम भूलिट्, एधाम असुलिट्। त्रीणि रूपाणि जातानि। इदानीं लिटः स्थाने अनुप्रयुज्यमानात् धातोः परः यः लिट्, तस्य स्थाने तिङादेशो विधेयः। स तिङादेशः परस्मैपद संज्ञको भवति, आत्मनेपद संज्ञको वा। यतोहि क्रिय धातुः ईत् वर्तते। ईतः ये धातवः भवन्ति तेभ्यः स्वरित ईतः कर्तृभिप्राये क्रियाफले इति सूत्रेण कर्तृगामिनी क्रियाफले आत्मनेपदं भवति, परगामिनी क्रियाफले परस्मैपदं भवति। अत्र क्रीलिट् इत्यत्र लिटः स्थाने परस्मैपद संज्ञकः तिवादिः अपि आदेशः प्राप्तः परगामिनी क्रियाफले। आत्मगामिनी क्रियाफले आत्मनेपदम् अपि प्राप्तम्। तत्र किं द्विविधौ अपि प्रत्ययौ भविष्यतः अथवा तयोः मध्ये कश्चन एक एव इति जिज्ञासायाम् अर्थः। क्रीलिट् इत्यत्र लिटः स्थाने परगामिनी क्रियाफले परस्मैपदे अपि प्राप्ते, आत्मगामिनी क्रियाफले आत्मनेपदे अपि प्राप्ते। तत्र व्यवस्थीयते, व्यवस्था विधीयते अनेन सूत्रेण। सूत्रमस्ति आम प्रत्ययवत् क्रियोनुप्रयोगस्य।
किमर्थम इदम उक्तम तत्र हेतु उक्तः क्रियस्तु क्रियाफले परगामिनी। क्रिय धातो परस्य लिटः स्थाने परगामिनी क्रियाफले परस्मै पदे प्राप्ते। यदा आत्मगामी क्रियाफलम तदा आत्मनेपदम भविष्यति, परंतु यदा परगामी क्रियाफलम तदा तु परस्मैपदम प्राप्तम भविष्यति। किंतु अत्र परस्मैपदम निष्ठमस्ति, आत्मनेपदम एव इष्टमस्ति। उभयत्रापि परगामिनी क्रियाफलेपि आत्मगामिनी क्रियाफलेपि उभयत्रापि आत्मनेपदम एव इष्टमस्ति। तत् कथं सेत्स्यति, तदर्थम इदं सूत्रम अस्ति। परगामिनी क्रियाफले अपि आत्मनेपद विधानार्थम इदं सूत्रम अस्ति। किं तत् सूत्रम? आम प्रत्ययवत् क्रियोनु प्रयोगस्य इति। अस्य सूत्रस्य व्याख्यायाम् अधिकः समयः अपेक्ष्यते। इदानीं समयः न्यूनः अवशिष्टः अस्ति, अतः मध्ये विरामः कर्तव्यो भविष्यति। तदर्थम् अत्रैव विरामो भवतु। अस्य सूत्रस्य व्याख्या श्वः करिष्यते। ओम शान्ति शान्ति शान्ति।